नमस्कारः शिवा भगिनी। नमस्ते उषा भगिनी। पूर्वम् अस्माभिः एका कथा श्रुता भगवद्विषयिका एवम्। तर्हि तथैव कश्चन यः दार्शनिकः विषयः भवेत् तेन कथायाम् ईषद् इतोपि आत्मज्ञानं कथया भवत् अवश्यं। तथा तादृश्यः कथाः बहवः सन्ति वाङ्मये कथाः सन्ति तत्र तत्त्वज्ञानप्रधानाः कथाः मह्यम् अत्यन्तं रोचन्ते। मम रोचकविषयम् अधिकृत्य त्वामपि पृष्टवती इति अहमेकां कथां स्मरामि, तां श्रावयामि। किं भवति, अस्माकं मनसि प्रायः मानवः कस्मात् आगतः, कथम् अस्माकं जन्म जातम् इति केचन जनाः नित्यं चिन्तयन्ति। एवमेव एकः राजा आसीत् कश्चन, तस्य मनसि अपि देवविषये जिज्ञासा जाता। अस्मान् यः सृष्टवान् तस्य गुणाः कथं भवति इति किञ्चित् एवं त्रयः प्रश्नाः तस्य सः तस्य प्रश्नानां सर्वे समेषाम् एवम् एकीकृत्य तस्य एकत्रीकृत्य तस्य त्रयं प्रश्नत्रयं निर्मितवान्। किमिति, अनेके प्रश्नाः तेषां सारत्वेन प्रश्नत्रयं निर्मितवान् एवमेव। देवः कां दिशां पश्यति भगवान्, पुनः सः कुत्र अस्ति, कुत्र तिष्ठति, एवं कुत्र अस्ति, कुत्र स्थितः, त्रयः प्रश्नः सः तृतीयः प्रश्नः सः किं करोति, किम् आचरति इति प्रश्नत्रयं। देवः कुत्र पश्यति, कां दिशां पश्यति, कुत्र तिष्ठति, किं करोति, किम् आचरति। एतेषु प्रश्नेषु मम एका जिज्ञासा, यदि पूर्वस्यां अस्ति तर्हि पश्चिमां दिशां पश्यति तदेव, किन्तु वयं दक्षिणे स्मः, दक्षिणायां दिशायां स्मः, अस्माकं प्रति न पश्यति किल, अतः तस्य एवं सन्देहः अस्ति, अस्मान् पश्यति वा न वा इति वा किमपि एवम् एवं सः सर्वान् पृच्छति स्म, तात्विकान्, पण्डितान्, कवीन् समाहूय, एवं मम मनसि प्रश्नाः सन्ति, कृपया समाधानं ददतु इति। केऽपि दातुं न शक्नुवन्ति, के जानन्ति भगवद्विषये, भगवान् अत्र तिष्ठति, एवं पश्यति, एवं करोति इति। कदाचित् सः उद्घुष्टवान्, एतेषां प्रश्नानां समाधानं वक्ष्यति, तेभ्यः महान् पुरस्कारः दीयते इति। पुरस्कारलोभात् अनेके जनाः आगताः, पठिताः, शिक्षिताः, पण्डिताः, सर्वे। यदा उद्घोषणं भवति राज्ञः, तदा तु पुनः यदि असमर्थाः तर्हि तेषां काचित् शिक्षा भवेत्, तथा नास्ति तथा नास्ति, एषः दैवविषये किल, स्वभावेन सः कोमलः अस्ति इति, सः क्रूरः नास्ति इति कारणेन एवम् उद्घोषणा, विपरीततया कोऽपि ये अनर्हाः भवन्ति केवलं यदि उत्साहेन आगच्छन्ति परन्तु न शक्नुवन्ति तेषां शिरच्छेदः भविष्यति, तेषां सर्वस्वं स्वीक्रियते, अपाक्रियते, अपाह्रियते इति किमपि न कृतं तेन। उद्घोषण सम्यक्, जिज्ञासुः राजा आसीत्। अतः कश्चन पशुपालकः आगतः। पशुपालकः नाम सः किं करोति, पशुरक्षः, पशुभिः सह तत्र विचरन् अस्ति सः, एवं। किन्तु सर्वे उक्तवन्तः, किम् एषः पशुपालकः किं वक्ष्यति, एते तु तात्विकाः विषयाः किल, प्रश्नाः तात्विका, किं राज्ञः अवमाननं क्रियते वा इति। पशुपालकः उक्तवान्, न तथा, यदि प्रथमं शृण्वन्तु, यदि न रोचन्ते तर्हि किमपि कुर्वन्तु इति। प्रथमं तु श्रोतव्यं, राजा अपि उक्तवान् कस्मिन् किं ज्ञानं वर्तते इति कोऽपि न जानाति, सः राजा विज्ञः आसीत्, अतः आगच्छतु वदतु इति सभां सः आहूतः, सभायां सः आहूतः आगतवान्, सभाम् आगतः, सर्वप्रथमं वद, मम प्रश्नं वद राजा, राजन् किञ्चित् तिष्ठ, अहं वक्ता, त्वं श्रोता, त्वं पृच्छकः अस्ति, प्रष्टा वक्तुः न्यूनः, न्यूनस्थाने वर्तते,
अतः त्वं तु सिंहासने उपविष्टः अहम् अधः तिष्ठामि एतेन अहं समाधानं वक्तुं मम रुचिर्न जागर्ति इति राजा तु एवं कथं वदति एषः इति अस्तु अस्तु किमपि यवक्ष्यति तत् शृणुमः पूर्वम् इति तं सिंहासने उपविष्टवान् उपवेशितवान् इति खलु उपवेशितवान् हा हा उपवेशितवान् सत्यं सत्यम् आ इति उपसर्गः तत्र अनावश्यकः तत्र सः प्रथमं प्रश्नम् अधुना पृच्छा इति सः पृच्छति देवः कुत्र पश्यति कां दिशां पश्यति इति सः उक्तवान् एकं दीपम् आनयतु इति दीपम् आनीय तत्र स्थापयन्ति अधुना सः पृष्टः दीपं कुत्र पश्यति इति उक्तम् सर्वे प्रश्नस्य प्रश्नः प्रश्नस्य प्रश्नः उत्तरं न तत्र तेन युक्तिरपि प्रदर्शिता युक्तिरपि उक्ता तत्र दीपं कां दिशां पश्यति कोऽपि वक्तुं न शक्यते एवं पूर्वदिशां पूर्वां दिशामेव पश्यति पश्चिमां दिशामेव पश्यति इति न तत् दीपं सर्वाः दिशाः पश्यति इति एकः दीपः अल्पः दीपः सर्वाः दिशाः द्रष्टुं शक्नोति तदानीं भगवान् परमात्मा कियान् महान् अस्ति सः सः तु सर्वत्र द्रष्टुं शक्नोति आमाम् अवगतं यदि सन्तृप्तः तर्हि एव वद सन्तृप्तः आम् सन्तोष पूर्णतया सन्तुष्टः अस्मि परमात्मा तु सर्वत्र पश्यति सः द्रष्टुं शक्नोति इति अधुना प्रश्न द्वितीयं प्रश्नं पृच्छति कः आसीत् देवः कुत्र तिष्ठति इति दुग्धमानयतु इत्युक्तवान् एकः एकस्मिन् पात्रे दुग्धमानीतं तत्र स्थापयतु अधुना सर्वे सभाजनाः अपि उत्सुकाः एषः किं करिष्यति किं वक्ष्यति इति सर्वे उत्सुकतया शृण्वन्ति स्म मन्त्रिणः सन्ति तत्र सेनाधिपाः सर्वे सैनिकाः सामान्यप्रजाः सर्वे राजसभायां सर्वे आसन् ते अपि शृण्वन्ति अधुना दुग्धमानीय अस्मिन् घृतमस्ति वा न वा इति पृष्टवान् अस्ति इति कुत्र अस्ति दर्शयतु दुग्धे घृतं कथं दर्शितुं शक्यते तत्र प्रथमम् अग्निसंस्कारः भवेत् तत्र अग्नौ तत्र उष्णता साधनीया पुनः तत्र तत्र आतञ्चनं स्थाप्य दधिं स्थापयित्वा पुनः तस्मिन् यः आमिक्षा वा किमपि उच्यते आमिक्षा यदा आगच्छति तत् स्वीकृत्य तस्य नवन् तत् मथित्वा तस्य नमन् नवनीतं कृत्वा पुनः तस्य अग्निना सह घृतस्य निर्माणं भवति अधुना दुग्धे घृतम् अस्ति वा न वा अस्ति कुत्र अस्ति सर्वत्र व्याप्तः अस्ति सारेण सारेण स्वीक्रियते किन्तु दुग्धे सर्वत्र अस्ति एकस्मिन् भागे पात्रस्य दक्षिणे भागे अस्ति वामभागे नास्ति इति वक्तुं शक्यते वा तदेव सः अपि उक्तवान् राजा अपि उक्तवान् यथा दुग्धे घृतमस्ति तादृशेन सः परमात्मा अपि समानभावेन सर्वत्र व्याप्तः समानभावेन एकत्र अधिकः अन्यत्र अल्पः इति नास्ति सर्वत्र समानेन व्याप्तः सन्तुष्टः वा न वा आम् सन्तुष्टः अस्मि अस्तु अधुना कश्चन विषयः व्याकरणेन सम्बद्धः वदतु अधुना यथा दुग्धे सर्वत्रापि सर्पिः घृतं वर्तते तथा देवः अपि सर्वत्र अस्ति एतस्य कश्चन अभिव्यापकम् अधिकरणम् इति किञ्चित् पारिभाषिकं पदं काचित् संज्ञा अभिव्यापकम् अधिकरणं सर्वत्रापि अवयव अवयविनोः तस्मिन् आधारे यः आधारः अस्ति अधुना आवामत्र उपविशावः आसन्दे सर्वत्रापि व्यापकत्वं नास्ति नास्ति एकत्र इतोपि व्यापकाभावः वर्तते अतः एतद् अभिव्यापकमिति न परन्तु घृते घृतं यद् दध्नि अथवा दुग्धे मिष्टभावः एवं तथा तिलेषु तैलम् इति तादृशान्येव उदाहरणानि तत्र प्रदर्शयन्ति तत्र सर्वस्मिन् आत्मा अस्ति सर्वस्मिन् आत्मा अस्ति इति एकम् उदाहरणं वदन्ति तथैव देवः सर्वत्र अस्ति ईश्वरः सर्वस्मिन् अस्ति इति अभिव्यापकः सः आधारः एष एव मुख्य आधारः एतस्यैव अधिकरणसंज्ञा भवति इति विचार्य अनन्तरं गौणस्यापि आधारस्य नाम औपश्लेषिक औपश्लेषिक नाम एतादृशः यत्र सम्पूर्ण आधाराध्येयभावः आधारत्वं न दृश्यते तत्रापि अधिकरणसंज्ञा भवति इति कारकप्रकरणे किञ्चित् अधुना भवत्याः पुस्तक निधाने कीदृशकं व्यापकत्वम् अस्ति
सर्वव्यापकत्वम् इत्येव अहं चिन्तये सम्यक् सन्ति एवमेव तस्यापि समाधानं लब्धम्। तृतीयप्रश्नस्य सः किमुक्तं भगवान् किम् आचरति किं करोति इति किं निर्वहति इति लोकं निर्वहति इति समाधानम्। किन्तु अयं पशुपालकः वदति अधुना त्वं कः राजा अस्मि त्वं कुत्र असि कदा असि त्वया कुत्र स्थातव्यं सिंहासने स्थातव्यम् अहं कः पशुपालकः मया कुत्र स्थातव्यम् अधः स्थातव्यम् अहं कुत्र अस्मि सिंहासने अस्मि कुतः अस्मि भगवत् विषयात् अस्मि भगवत् कारणेन भगवती भवतः जिज्ञासा जाता इति भगवत् विषयं प्रष्टुं मां त्वम् आहूतवान् अहमत्र आगत्य सिंहासनं एतादृशमेव भगवान् अपि आचरति ये अधः स्थिताः तान् उद्धरति ये ऊर्ध्वं गत्वा अहङ्कारादिकं दम्भादिकम् अनुभवन्ति अन्यान् पीडयन्ति अन्यजनान् तान् अधः पुनः स्थापयति सः परित्राणाय साधूनां विनाशाय च दुष्कृतां सत्यमुक्तं एवं कर्मानुसारेण येषां कर्माणि उन्नतानि भवन्ति तेषाम् उन्नता गतिः दीयते तेभ्यः येषां नीच आचरणं भवति तेषां नीचस्थानमेव तेभ्यः तैः प्राप्यते प्रापयते भगवता एवं भगवान् आचरति इति अनेन महान् आनन्दः राज्ञा प्राप्तः एतादृशं दीपेन दुग्धेन एवम् आचरणेन परिवर्तन स्थानपरिवर्तनेन तत् आचर्य त्वं मह्यम् एवं सर्वं प्रदर्शितवान् इति अहं महान्तम् आनन्दम् अनुभवामि इति ताम् आलिङ्ग्य तस्मै धनं दत्त्वा सः प्रेषितवान् एवम् अस्ति कथा। उत्तमा कथा सत्यं। नाम एतेषां त्रयाणां प्रश्नानां लौकिकैः उदाहरणैः आचरणेन च समाधानानि प्रदर्शितानि तेन पशुपालकेन इति पशुरक्षकः चिन्तयतु तस्य भगवद्विषये एवं तात्विकं ज्ञानम् अस्ति वा इत्युक्ते न सः लौकिक उदाहरणेषु एव स्वस्य बुद्धिं सः स्थापयित्वा सः शिक्षितवान् स्वयं सः ज्ञातवान् तत् अन्यस्मै अपि ज्ञापितवान् दीपं दृष्ट्वा वयं दीपं शतवारं दृष्टवन्तः किन्तु दीपं सर्वत्र पश्यति इति भावः अस्मिन् अस्मासु अस्ति वा नास्ति तस्मिन् पशुरक्षके आसीत् तदेव ज्ञानं राज्ञे अपि ज्ञापितवान्। उत्तमा अस्ति कथा भगिनी अत्यन्तम् उपकृताः वयम् अनया कथया धन्यवादाः। अस्तु अन्यां कथां स्वीकृत्य पुनः मिलिष्यामः अवश्यम् अवश्यं प्रतीक्षामहे वयं क्षमहमपि उपकृताः।